ॐ नमो भगवते वासुदेवाय। नवमः स्कन्धः अथ त्रयोविंशोऽध्यायः। श्रीशुक उवाच अनोः सभा नरश्चक्षुः परोक्षश्च त्रयः सुताः। सभा नरात् कालनरः सृञ्जयस्तत्सुतस्ततः। जनमे जयस्तस्य पुत्रो महाशीलो महामनाः। उषी नरस्तितिक्षुश्च महामनस आत्मजौ। शिबिर्वनः समिर्दक्षश्चत्वारोऽसि नरात्मजाः। वृषादर्भः सुवीरश्च मद्रः कैकेय आत्मजाः। शिवेश्चत्वार एवांस्तितिक्षोश्च रुषद्रथः। ततो हेमोऽथ सुतपा बलिः सुतपसोऽभवत्। अङ्गवङ्गकलिङ्गाद्याः सुहुमपुण्ड्रान्ध्रसंहिताः। जज्ञिरे दीर्घतमसो बलेः क्षेत्रे महीक्षितः। चक्रुः स्वनाम्ना विषयान् षडिमान् प्राच्यकांश्च ते। खनपानोऽङ्गतो जज्ञे तस्माद्दिविरथस्ततः। सुतो धर्मरथो यस्य जज्ञे चित्ररथो प्रजाः। रोमपाद इति ख्यातस्तस्मै दशरथः सखा। शान्तां स्वकन्यां प्रायच्छ दृश्यशृङ्ग उवाहतां। देवे वर्षति यं रामा आनिन्युर्हरिणीसुताम्। नाट्यसङ्गीतवादित्रैर्विभ्रमालिङ्गनार्हणैः। शतुराज्ञो नपत्यस्य निरूप्येष्टिं मरुत्वतः। प्रजामदात् दशरथो येन लेभे प्रजाः। चतुरङ्गो रोमपादात् पृथुलाक्षस्तु तत्सुतः। बृहद्रथो बृहत्कर्मा बृहद्भानुश्च तत्सुताः। आद्याद् बृहन्मनास्तस्मात् जयद्रथ उदाहृतः। विजयस्तस्य सम्भूत्यां ततो धृतिरजायत। ततो धृतव्रतस्तस्य सत्कर्माधिरथस्ततः। योऽसौ गङ्गातटे क्रीडन् मञ्जूषान्तर्गतं शिशुं। कुन्त्यापविद्धं कानीन मनपत्यो करोत्सुतं। वृषसेनः सुतस्तस्य कर्णस्य जगतीपतेः। द्रुहियोश्च तनयो बभ्रुः सेतुस्तस्यात्मजस्ततः। आरब्धस्तस्य गान्धारस्तस्य धर्मस्ततोऽधितः। धृतस्य दुर्मनास्तस्मात् प्रचेताः प्राचेतसं शतम्। म्लेच्छाधिपतयो भुवन् नुदीचीं दिशमाश्रिताः। तुर्वसोश्च सुतो वह्निर्भर्गोऽथ भानुमान्। त्रिभानुस्तत्सुतोऽस्यापि करन्धम उदारधीः। मरुतस्तत्सुतो पुत्रः पुत्रं पौरवमन्वभूत्। दुष्यन्तः स पुनर्भेजे स्वं वंशं राज्यकामुकः। ययातेर्ज्येष्ठपुत्रस्य यदोर्वंशं नरर्षभ। वर्णयामि महापुण्यं सर्वपापहरं नृणां। यदोर्वंशं नरः श्रुत्वा सर्वपापैः प्रमुच्यते। यत्रावतीर्णो भगवान् परमात्मा नराकृतिः। यदोः सहस्रजित्क्रोष्टा नलो रिपुरिति श्रुताः।
चत्वारः सूनवस्तत्र शतजित् प्रथमात्मजः महाहयो वेणुहयो हैहयश्चेति तत्सुताः धर्मस्तु हैहयसुतो नेत्रः कुन्तेः पिता ततः सोऽहञ्जिरभवत् कुन्तेर्महिष्मान् भद्रसेनकः दुर्मदो भद्रसेनस्य धनकः कृतवीर्यसूः कृताग्निः कृतवर्मा च कृतौजा धनकात्मजाः अर्जुनः कृतवीर्यस्य सप्तद्वीपेश्वरोऽभवत् दत्तात्रेयाद्धरेरंसात् प्राप्तयोगमहागुणः न नूनं कार्तवीर्यस्य गतिं यास्यन्ति पार्थिवाः यज्ञदानतपोयोग श्रुतवीर्यजयादिभिः 85,000 ह्यव्याहतबलः समाः अनष्टवित्तस्मरणो बुभुजेक्षय्य षड्वसु तस्य पुत्रसहस्रेषु पञ्चैवोर्वरितामृधे जयध्वजः शूरसेनो वृषभो मधुरूर्जितः जयध्वजात्तालजङ्घस्तस्य पुत्रशतं त्वभूत् क्षत्रं यत्तालजङ्घाख्यमौर्वतेजोपसंहृतम् तेषां ज्येष्ठो वीतिहोत्रो वृष्णिः पुत्रो मधोः स्मृतः तस्य पुत्रशतं त्वासीत् वृष्णिज्येष्ठं यतः कुलं माधवा वृष्णयो राजन् यादवाश्चेति संगिताः यदुपुत्रस्य चक्रोष्टोः पुत्रो वृजिनवांस्ततः स्वाहिस्ततो रुषे कुर्वै तस्य चित्ररथस्ततः ससबिन्दुर्महायोगी महाभोजो महानभूत् 14 महारत्नश्चक्रवर्त्यपराजितः तस्य पत्नी सहस्राणां दशानां सुमहायशाः 10,00,000 पुत्राणां तास्वजीजनत् तेषां तु षट्प्रधानानां पृथुस्रवस आत्मजः धर्मो नामो सनातस्य हयमेधशतस्य याट् तत्सुतो रुचकस्तस्य पञ्चाशन्नात्मजाः शृणु पुरुजित् रुक्मरुक्मेषु पृथुज्यामघसंगिताः जामघस्त्वप्रजोऽप्यन्यां भार्यां शैव्यापतिर्भयात् नाविन्दच्छत्रुभवनात् भोज्यां कन्या महारसीत् रथस्थां तां निरीक्ष्याः शैव्यापतिममर्षिता केयं कुहकमत्स्थानं रथमारोपितेति वै स्नुषा तवेत्यभिहिते स्मयन्ती पतिमब्रवीत् अहं वन्ध्यासपत्नी च स्नुषा मे युज्यते कथं जनयिष्यसि यं राज्ञी तस्येयमुपयुज्यते अन्वमोदन्त तद्विश्वे देवाः पितर एव च शैव्यागर्भमधात् काले कुमारं सुषुवे शुभं सविदर्भ इति प्रोक्त उपयेमे स्नुषां सतीम्। ओम जय जय श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां नवमस्कन्धे यदुवंशानुवर्णने त्रयोविंशोऽध्यायः। श्रीकृष्णार्पणमस्तु।